श्रीगणेशाय नमः। अथ श्री पंचदेवता स्तोत्रम्। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्वान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषां त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान् नैऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा
भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासी गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान् महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः विनश्यन्ति हनुमंस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते मङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकं
एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्वान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि ॐ पारिजातप्रियो योगी हनुमान् नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान् नैऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी
योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान् महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः विनश्यन्ति हनुमंस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। मङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः
विष्णुशम्भुशिवा सूर्य गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णुशिवा सूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि ॐ पारिजातप्रियो योगी हनुमान् नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान् नैऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासि गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान्
महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः विनश्यन्ति हनुमंस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते मङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य
हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि ॐ पारिजातप्रियो योगी हनुमान् नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान् नैऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो द्वन्द्वभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासी गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान् महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः
जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नाम पदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः विनश्यन्ति हनुमंस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। मङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्वान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह
दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि ॐ पारिजातप्रियो योगी हनुमान् नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैरितवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो द्वन्द्वभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासी गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान् महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः
प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषं प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। मङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्वान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु
गणेशाख्यान्नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान् नैऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासी गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान् महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः
विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। मङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे
शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान्नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैरितवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारीयतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासी गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान् महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः विनश्यन्ति हनुमंस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यं आरोग्यं दीर्घमायुषम्
प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। मङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्त्येषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्र
स्तोत्रम् अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् नृहरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीति पाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान् नैऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यासंसेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतून् ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभीषुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकाम प्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चीरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वावृषोदरः सूर्योपलायितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाको हर्षदो हर्षणप्रियः सुलभः सुव्रतो योगी योगिसेव्यो भयापहः वालाग्निमथितानेको लङ्कावासी गृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमशो महान् महादंष्ट्रो महाशूरः सद्गतिः सत्परायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमंस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवं च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैः उच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्य पापक्षुद्पमृत्यवः विनश्यन्ति हनुमंस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यम् आरोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। मङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च
ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्रीपञ्चदेवता हनुमद्देव मङ्गलदेवार्पणमस्तु।